ॐ नमो नारसिंहाय तीक्ष्णद्रंष्टाय ते नमः। नमो वज्रनखायैव विष्णवे जिष्णवे नमः। सर्वबीजाय सत्याय सर्वचैतन्यरूपिणे सर्वधाराय सर्वस्मै सर्वगाय नमो नमः। विश्वस्मै विश्वबन्धाय वीरिञ्चि जनकाय च वागीश्वराय वेद्याय वेधसे वेदमूलये। नमो रुद्राय भद्राय मङ्गलाय महात्मने करुणाय तुरीयाय शिवाय परमात्मने। हिरण्यकशिपु प्राणहरणाय नमो नमः। प्रह्लाद ध्यायमानाय प्रह्लादार्तिहराय च प्रह्लाद स्थिरसाम्राज्य दायकाय नमो नमः। दैत्यवक्षो विदलन व्याघ्रवज्रनखाय च अन्त्रमाला विभूषाय महारुद्राय ते नमः। नमो उग्राय वीराय जलते भीषणाय च सर्वतोमुखदुर्वार तेजविक्रमशालिने। नारसिंहाय रौद्राय नमस्ते मृत्युमृत्यवे। मत्साद्यानन्तकल्याण लीलावैभवकारिणे नमो बूह चतुष्काय दिव्यार्चारूपधारिणे। परस्मै पाञ्चजन्यादि पञ्चदिव्यायुधाय च त्रिशाम्ने च त्रिधाम्ने च त्रिगुणातीतमूर्तये। जोगारूढाय लक्ष्माय मायातीताय मायिने मन्त्रराजाय दुर्दोष शमनायष्टदाय च नमः। किरीटिहारादि दिव्याभरणधारिणे सर्वालङ्कारयुक्ताय लक्ष्मीलोलाय ते नमः। आकण्ठहरिरूपाय चाकण्ठनररूपिणे चित्राय चित्ररूपाय जगच्चित्रतराय च सर्ववेदान्तसिद्धान्तसारसत्यमयाय च सर्वमन्त्राधिदेवाय स्तम्भडिम्भाय शम्भवे। नमो हस्तनन्तकल्याणगुणरत्नाकराय च भगवच्छब्दवच्याय वागतीताय ते नमः। कालरूपाय कल्याय सर्वाज्ञाय घहारिणे गुरवे सर्वसत्कर्म फलदाय नमो नमः। अशेषदोषदूराय सुवर्णायात्मदर्शिने वैकुण्ठपदनाथाय नमो नारायणाय च। केशवादिचतुर्विंशत्यवतारस्वरूपिणे जीवेशाय स्वतन्त्राय मृगेन्द्राय नमो नमः। ब्रह्मराक्षसभूतादि नानाभयविनाशिने अखण्डानन्दरूपाय नमस्ते मन्त्रमूर्तये। सिद्धये सिद्धिबीजाय सर्वदेवात्मकाय च सर्वप्रपञ्चजन्मादि निमित्ताय नमो नमः। शङ्कराय शरण्याय नमस्ते शास्त्रयोनये ज्योतिषे जीवरूपाय निर्भेदाय नमो नमः। नित्यभागवताराध्य सत्यलीलाविभूतये नरकेशरिताव्यक्त सदसन्मयमूर्तये सत्यामात्रस्वरूपाय स्वाधिष्ठानात्मकाय च संशयग्रन्थिभेदाय सम्यग्ज्ञानस्वरूपिणे सर्वोत्तमोत्तमेशाय पुराणपुरुषाय च पुरुषोत्तमरूपाय साष्टाङ्गं प्रणतोऽहस्महम्। नाम्नामष्टोत्तरशतं श्रीनृसिंहस्य य पठेत् सर्वपापविनिर्मुक्तो सर्वेष्टार्थानवाप्नुयात्।